वाचन्न सददात्मनेक किरणः त्रैलोक्य दीपोरभिः स्वागतं भवतां समेषां ज्योतिषशास्त्रस्य ई पाठशाला कार्यक्रमे। अद्य विषयः भवति ज्योतिषगणितं। पत्रं विद्यते नवमं पञ्चसिद्धान्तिका इव। पाठः एकत्रिंशः। अत्र ब्रह्मस्फुटसिद्धान्तः इति अयं विषयः भवति। ब्रह्मस्फुटसिद्धान्तः इति ग्रन्थः कश्चित्। तर्हि अस्य उद्देश्यं किम्, अस्य पाठ्यक्रमस्य लक्ष्यं किम् इति अस्माभिः आदौ ज्ञातव्यम्। यतोहि प्रयोजनं नास्ति चेत् न बन्धोऽपि प्रवर्तते। अस्य पाठस्य निम्नलिखितानि उद्देश्यानि सन्ति। ज्योतिषशास्त्रे ब्रह्मस्फुटसिद्धान्तस्य वैशिष्ट्यज्ञाने अवश्यं दक्षाः भविष्यन्ति। ब्रह्मसिद्धान्तस्य विविधपक्षाणां ज्ञानं भविष्यति। पञ्चसिद्धान्तिकायां तस्य बीजमिति ज्ञानम् अवश्यं भवति। परवर्तिग्रन्थेषु ब्रह्मस्फुटसिद्धान्तस्य कः प्रभावः इति ज्ञातुं कुशलः भविष्यति। एवं ब्रह्मणः कालपर्यालोचके छात्राः दक्षाः ब्रह्मणः कालपर्यालोचने छात्राः दक्षाः भविष्यन्ति। परिचयः, अस्य ग्रन्थस्य परिचयः, अस्माभिः ग्रन्थविषये अस्माभिर्ज्ञातव्यं केन ग्रन्थः रचितः, कदा रचितः, के विषयाः अत्र उपस्थिताः सन्ति, एतत् सर्वम् अस्माभिः ज्योतिषशास्त्रीयायां सिद्धान्तपरम्परायाम् आचार्यब्रह्मगुप्तस्य महत्त्वपूर्णं स्थानम् अस्ति। एतैः वैदिकपौराणिकमतानुसारं ज्योतिषशास्त्रस्य विविधाः सिद्धान्तपक्षाः स्वकृतौ निरूपिताः सन्ति। पञ्चाशदुत्तरद्विशततमशालिवाहनशके गणकचक्रचूडामणिः ब्रह्मगुप्ताचार्यः किमिति गणकचक्रचूडामणिः इति आविश्चकार ब्रह्मसिद्धान्तञ्च तत्र इति ग्रन्थञ्च निर्ममे इति तत्र व्याख्या विद्यते। इति तु ब्रह्मस्फुटसिद्धान्तस्य संध्याध्याये आचार्येण तत्र उक्तम्। तत्र स्वयमेव ब्रह्मगुप्तेन उक्तं, श्री चापवंशतिलके श्रीव्याघ्रमुखे नृपे शक नृपाणां पञ्चाशत्संयुक्तैः वर्षशतैः पञ्चभिरतीतैः ब्राह्मः स्फुटसिद्धान्तः सज्जनगणिकगोलवित्प्रीत्यै त्रिंशद्वर्षेण कृती विष्णुसुत ब्रह्मगुप्तेन। तर्हि यदा सः त्रिंशद्वयस्कः आसीत् तदा एव अनेन ब्रह्मस्फुटसिद्धान्तः रचितः। पश्यन्तु, अतः प्रतीयते यत् ब्रह्मगुप्तः जिष्णुगुप्तस्य पुत्रः, त्रिंशद्वर्षे एव ब्रह्मस्फुटसिद्धान्तः अनेन रचितः इति। आचार्यब्रह्मगुप्तस्य जन्मविषये समेषां विदुषां नैकवत्यं, यथा वराहमिहिराचार्यस्य विषये भवति तथा अस्य विषयेपि तत्र मतभेदः विद्यते। गुप्तपदेन वैश्यकुलोत्पन्नः अयम् आसीदित्यपि तत्र ज्ञातुं शक्यते। तत्र बहूनां तत्र मतम् एवं विद्यते, गुर्जरदेशमध्ये भिन्नबालनग्राम एवास्य जन्मस्थलमासीदिति बहूनां पाश्चात्यानां गवेषणया सिद्ध्यति। गुर्जरप्रान्तीयज्योतिर्विदां मुखकथातोपि भिन्नबालको अधुना भिन्नबालनाम्ना प्रसिद्धः ग्रामः एव आचार्यस्य जन्मस्थानं सिद्ध्यति। ब्रह्मगुप्ताचार्याणां भिन्नमालग्रामे एव गुर्जरप्रदेशस्य राजधानी आसीदिति चीनादेशीय तत्र कश्चन आचार्यः लिखितवान् अस्ति। अत्र इदमपि विचारणीयं, यतः विविधाः ब्रह्मसिद्धान्ताः आसन्, पूर्वम् आचार्यैः परिगृह्यमाणोऽपि ब्रह्मसिद्धान्तः साम्प्रतं बहुरूपो विवेकपथम् अवतरत्। अर्थात् आचार्यब्रह्मगुप्तकृतब्रह्मस्फुटसिद्धान्तातिरिक्ताः त्रयश्चत्वारो वा ब्रह्मसिद्धान्ताः सन्तीति ज्ञायते। एकस्तावत् विष्णुधर्मोत्तरपुराणान्तर्गतः सुप्रसिद्धः एव, यतोहि विष्णुधर्मोत्तरे फलितविषयाणां चर्चा संकीर्णा तत्र भूयांसः तत्र संकीर्णा चर्चा विद्यते।
भूयांश सिद्धांत विषयाः अपि उपलभ्यन्ते। तत्र भगणादिषु बहुत्र अंशतः ब्रह्मगुप्त लेख संवादो घटते च। एतेन निःसंशयं ब्रह्मगुप्तो विष्णुधर्मोत्तर पुराणान्तर्गत ब्रह्मसिद्धांत विषयान् स्वसिद्धान्तग्रन्थे परिष्कृत्य परिवर्त्य च गृहीतवान् इति सिद्ध्यति। नलिकावेदद्वारेण द्वारा ब्रह्माचार्येण ग्रहादिसाधनं वीतं, ततः पुनः ब्रह्मसिद्धान्तं संशोध्य नवीनं ब्रह्मस्फुटसिद्धान्तं रचितवान् ब्रह्मगुप्तः इति ज्ञातुं शक्यते। यथा तेन उक्तं, ब्रह्मोक्तं ग्रहगणितं महता कालेन यत्खिलीभूतम् अभिधीयते स्फुटं तज्जिष्णुसुत ब्रह्मगुप्तेन, संसाध्यं स्पष्टतरे बीजं नलिकादियन्त्रेभ्यः तं संस्कृतेभ्यः कर्तव्यो निर्णयादेशौ। द्वितीयो ब्रह्मसिद्धान्तः साकल्यसंहितान्तर्गतः भवति। अयं साकल्योक्तसिद्धान्तः ब्रह्मनारदसंवादरूपः अध्यायशर्कात्मकः भवति। क्वचित् प्राचीनपुस्तके सप्त अध्यायाः अपि सन्ति। तद्यथा ग्रन्थादौ ध्यानयोगसमारूढं ब्रह्माणं त्रिजगद्गुरुम् अभिवन्द्य सुखासीनो नारदः परिपृच्छत इति विद्यते। तथा च ग्रन्थान्ते तत्र कस्मै एतत् सिद्धान्तः उपदेश्यः इति, न देयं यस्य कस्यापि रहस्यं शास्त्रमुत्तमम् एतद्देयं सुशिष्याय अनुवत्सरवासिने, तत्र सर्वेभ्यः उपदेष्टुं न शक्यते। तत्र कः शास्त्रस्य अधिकारी भवेत् इति ज्ञात्वा तत्र अनुवत्सरवासिने इत्युक्ते एकसंवत्सरं न्यूनातिन्यूनं यः गुरुसन्निधौ भवति तस्मै एव एतत् शास्त्रम् उपदेष्टव्यम् इति ब्रह्मगुप्तः वदति। तृतीयः ब्रह्मगुप्त तत्र ब्रह्मसिद्धान्तः वराहवीराचार्य पञ्चसिद्धान्तिक उक्तः भवति। सम्प्रति पञ्चसिद्धान्तिकापुस्तकं विशुद्धं न लभ्यते, यथा वेदाङ्गज्योतिषे लघतकृतौ केवलं सूर्याचन्द्रमसोरेव वर्णनं उपलभ्यते, तत्रैव पञ्चसिद्धान्तिकोक्त पितामहसिद्धान्ते केवलं सूर्यचन्द्रयोरेव गणितं दृश्यते। चतुर्थमपि ब्रह्मसिद्धान्तं तत्र एवं वक्तुं शक्यते, प्रणिपत्यमनेकं मत्यां देवतां परब्रह्म प्रणिपत्यैकमेकं कं सत्यां देवतां परं ब्रह्म आर्यभटस्त्रीणि गदति गणितं कालक्रियां गोलम्। आचार्यभटीयम् आर्यभटीयं नाम नाम्ना पूर्वं स्वायम्भुवं सदा सद्यत सुकृतायुषोः प्रणाशं कुरुते प्रतिकञ्चुकं योऽस्य इत्यार्यभटीये उपक्रममुपसंवराभ्यां काचन ब्रह्मकृतिः उन्नीयते। इत्थं चतुर्षु ब्रह्मस्फुटसिद्धान्तेषु आचार्य ब्रह्मगुप्तप्रणीतस्य ब्रह्मस्फुटसिद्धान्तस्य विमर्शनं पाठेऽस्मिन् अस्माभिः क्रियते। अत्र पारिभाषिकपदानि कानि सन्ति, तेषां कः अर्थः इति किञ्चित् पश्यामः। जिष्णुजः इत्युक्ते ब्रह्मगुप्तः, खिलीभूतं नष्टम् इत्यर्थः, स्फुटः स्पष्टः, द्युचरः ग्रहः, चारः इत्युक्ते गतिः ग्रहाणां गतिः, अनुवत्सरवासिने गुरुपरम्परायां गुरुसमीपं संवत्सरं पर्यन्तं स्थीयमाणे इत्युक्ते एकसंवत्सरं यावत् न्यूनानिन्यूनं तत्र शिष्यः गुरुसन्निधौ भवेत्। इतः परं भङ्गी वृत्तप्रतिवृत्तयोः सामसिकं क्षेत्रं, यथा तत्र प्रतिवृत्तभङ्गी नीचोच्चवृत्तभङ्गी इत्यादि तत्र क्षेत्राणि सन्ति। कुट्टकः, एतत् गणितविधानं विद्यते एकं, यस्मिन् गणिते भाज्यहरक्षेपवशात् गुणलब्ध्योः आनयनं भवति सः कुट्टकः। तत्र कुट्टकम् आधारीकृत्य अस्माभिः तत्र ग्रहगणितस्य बहवः विषयाः तत्र सम्पाद्यन्ते। भाज्योहारक्षेपकश्चापवर्त्यः केनाप्यादौ सम्भवे कुट्टकार्थं, येन छिन्नौ भाज्यहारौ न तेन क्षेपश्चेतत् दुष्टबुद्धिष्टमेव। ब्रह्मस्फुटसिद्धान्तस्य तत्र परिचयं पश्यामः। ब्रह्मस्फुटसिद्धान्ते समष्टितया अष्टोत्तरसहस्रमिताः आर्याः सन्ति।
इति स्वयमेव आचार्येण प्रोक्तं विद्यते स्वग्रन्थे यथा हि संज्ञाध्याये भट ब्रह्माचारी ब्रह्माचार्येण जिष्टुतरयेन गणितगोलविदः आचार्य आर्याष्टसहस्रेण स्फुटसिद्धान्तकृतो ब्राह्मः इति। परन्तु आचार्येण प्रत्यध्यायानां उपसंहारश्लोके तदध्याये समागतानां आर्याणां संख्या लिखिता विद्यते। तत्र न सामञ्जस्यं भवति इति प्रदर्श्यते। यथा मध्यमाधिकारे मध्यगतिः त्रिषष्ट्यार्याणां प्रथमः इत्युक्ते त्रिषष्टि आर्याः सन्ति। स्पष्टाधिकारे स्फुटगतिरध्यायः सप्तषष्टिरार्या द्वितीयः सप्तषष्टिमिताः आर्याः। त्रिपृष्टाधिकारे षष्टि आर्याणां त्रिपृष्टाधिकार्यः तत्र षष्टि आर्याणां त्रिपृष्टाधिकारस्तृतीयः षष्टिसंख्याकाः आर्याः तत्र सन्ति। चन्द्रग्रहणाधिकारे चन्द्रग्रहणाध्यायो विंशतिरार्याश्चतुर्थः तत्र विंशति आर्याः तत्र सन्ति। सूर्यग्रहणाधिकार्ये आर्या षड्विंशति अर्कग्रहणं पञ्चमोऽध्यायः षड्विंशतिसंख्याकाः आर्याः तत्र सन्ति। उदयास्ताधिकारे उदयास्तमयाध्यायः षष्ठो द्वादशभिरध्याय आर्याभिः इति इत्युक्ते तत्र द्वादश आर्याः सन्ति। चन्द्रशृङ्गोत्यधिकारे तु आर्याष्टादश चन्द्रशृङ्गोन्विति सप्तमोऽध्यायः इति तत्र अष्टादश आर्याः तत्र विद्यन्ते। चन्द्रच्छायाधिकारे एषः विशिष्टः अध्यायः आर्याभिर्नवभिरयं चन्द्रच्छायाष्टमोऽध्यायः इति तत्र नव आर्याः गुभिताः। ग्रहीत्यधिकारे तु षड्विंशतिरार्याणां नवमो ग्रहमेलनाध्यायः इत्युक्ते ग्रह इत्याधिकारः षड्विंशति आर्याः सन्ति। ग्रहीत्यधिकारे अध्यायो भग्रहयुतिरार्याणां सप्ततिर्दशमः इति सप्तति आर्याः तत्र उक्तास्सन्ति। एवम् आहत्य सप्तसप्तत्यधिकत्रिशतम् आर्याः भवन्ति। परन्तु मध्यमाधिकारतः भग्रहयुत्यधिकारस्य पञ्चषष्टितमायां षट्षष्टितमायाम् अष्टसप्तत्यधिकत्रिशतमिताः पठिताः सन्ति। तेन किञ्चित् व्यत्यासः आगतः। तद्यथा मध्यगतिस्पष्टगतिपृष्ठपृष्ठाः चन्द्रभास्करग्रहणे उदयास्तमयौ प्रतिघटविन्दुशृङ्गोन्नतिच्छाये ग्रहयोगो भ्रग्रहयुतिरार्या त्रिशति युता अष्टसप्तत्या अध्यायदशभिर्धूलीकर्म दोषैर्विना ब्राह्मे इत्यादिभिः प्रतीयते यदुपलब्धग्रन्थेषु कदाचित् आर्यात्रुटिः कुत्रचित् आर्या प्रक्षेपो जातो वा विद्यते। एतदनन्तरम् अग्रिमेषु अध्यायेश्च के के विषयास्सन्ति, कति आर्याः सन्ति इति। तन्त्रपरीक्षणाध्याये तन्त्रपरीक्षायाम् आर्याणां त्रिषष्टिरेकादशोऽध्यायः त्रिषष्टि तत्र आर्याः विद्यन्ते। गणिताध्याये सङ्कलितादि आर्या षट्षष्टिद्वादशोऽध्यायः इति षट्षष्टि आर्याः उक्ताः। मध्यगत्युत्तराध्याये मध्योत्तरम् एकोनविंशत् पञ्चाशत् त्रयोदशाध्यायः एकोनपञ्चाशत् आर्याः तत्र सन्ति। स्फुटगत्युत्तराध्याये आर्याणां पञ्चाशत् चतुर्भिरधिका चतुर्दशो अध्यायः चतुःपञ्चाशत् आर्याः। त्रिपृष्ठोत्तराध्याये पञ्चदशस्त्रिपृष्ठस्योत्तरं यदिह नोक्तम्। तत्र आर्याः गोल तत्र गोलप्रेक्षबुद्धिमता षष्टि आर्याः तत्र सन्ति। ग्रहणोत्तराध्याये ग्रहणोत्तरकेन्दोः षट्चत्वारिंशद् आर्याणां शृङ्गोन्यत्युत्तराध्याये शशिशृङ्गोन्युत्तर आर्या दशकेन सप्तदश इति दश आर्याः। पुट्टकाध्याये आर्याः त्र्यधिकशतेन च कुट्टकः अष्टादशोऽध्यायः इति त्र्यधिकशतम् आर्याः भवन्ति।
शङ्कुच्छायादि ध्यानाध्याये अध्यायो विंशत्यार्याणाम् एकोनविंशोऽयम् विंशतिरार्याः तत्र सन्ति। छन्दश्चित्युत्तराध्याये द्वाविंशतिरार्याणां छन्दश्चित्युत्तराध्यायः इति द्वाविंशत्यार्याः तत्र सन्ति। गोलाध्यायः तत्परं गोलाध्यायः सप्तत्यार्याणां तत्र भवति इत्युक्ते सप्तति आर्याः तत्र सन्ति। यन्त्राध्याये अध्याये द्वाविंशे द्वाविंशः यन्त्रेषु अष्टपञ्चाशत् तत्र आर्याः सन्ति। मानाध्याये आर्यद्वादशभिर् अयं मानाध्यायस्त्रयोविंशः इति द्वादश आर्या एव सन्ति। संज्ञाध्याये च आयात्रयोदशोऽयं संज्ञाध्यायश्चतुर्विंशः इति त्रयोदश आर्याः। एवं सर्वेषाम् आर्याणां योगः अष्टाधिकसहस्रं भवति। अत्र संज्ञाध्यायोक्त आर्या अष्टसहस्रेण स्फुटसिद्धान्तः इत्यस्य प्रत्यध्यायं तत्र श्लोकोक्तसङ्ख्यागणनया स्पष्टं यद्याचार्योऽपि सामञ्जस्यं नास्ति। परन्तु कालान्तरे तत्र ग्रन्थे श्लोकाः प्रक्षिप्ताः इति तत्र कदाचित् प्रक्षिप्ताः न भवेयुः इति धिया आचार्येण तत्र सङ्ख्या निर्दिष्टा भवेत्। अतो हि समुपलब्धेषु कुत्रचित् अध्यायेषु त्रुटित्वं कुत्रचित्र दृश्यते। उपलब्धपुस्तकेषु पञ्चविंशतितमे अध्याये वस्तुतः ब्रह्मगुप्तघृतो ध्यानग्रहोपदेशाध्यायः इति वर्तते। अत्र बहुषु पद्यानि स्खलितानि भवन्ति। महामहोपाध्यायसुधाकरद्विवेदिना संशोध्य तत्र मुद्रितानि सन्ति। सिद्धान्तस्य अस्य चतुर्विंशतितमे अध्याये अन्तिमे संज्ञाध्याये निरूपितं विद्यते यत् गणितेन फले सिद्धिर् ब्राह्मे ध्यानग्रहे यतोऽध्याये ध्यानग्रहो द्विसप्ततिरार्याणां न लिखितोऽत्र मया इति सूचितम् इति नवमश्लोकेन ध्यानग्रहोपदेशाध्यायस्य रचनं सिद्धान्तरचनातः पूर्वं विभाति। परन्तु तत्र अहर्गणप्रसाधनप्रकारेण सिद्धान्तरचनाकालः एव अस्य काले एव अस्य रचना सिद्ध्यति। उपलब्धग्रन्थेषु पञ्चविंशतितमे अन्तिमे अध्याये संज्ञाध्याये गणितेन फले सिद्धिर्बाले ध्यानग्रहे यतोऽध्याये ध्यानग्रहो द्विसप्ततिरार्याणां न लिखितोऽत्र मया। अग्रे च ब्रह्मस्फुटसिद्धान्ते वक्ति यत् पञ्चाशत्सन्तु संयुक्तैः वर्षशतैः पञ्चभिर्वा न शाकः तिष्ठेऽर्के वसुवेदैः चन्द्रेन्द्रैस्ताडितः क्रमशः। एवमेव अग्रे पञ्चाब्धियुतोऽधः षष्ठिभाजितो लब्धियुक् सरसवेदः मध्यशशिविश्वैर्भाजितो अभ्यतिकमासाः स्युः। तैरुपरितनयुक्तो मासगणो अभ्यधिको शेषकशुद्धः घटादिको घटिकादिको भचक्र रविखशेषो भवेदाभिः इति उल्लिखितं विद्यते। ब्रह्मस्फुटसिद्धान्तस्य वैशिष्ट्यं किम् इति इतः परं वयं पश्यामः। ग्रन्थेऽस्मिन् ब्रह्मगुप्ताचार्येण बहूनां पूर्वाचार्याणां नामानि उल्लिखितानि भवन्ति। यथा लाटात् सूर्यशशाङ्कौ मध्याविन्दूच्च चन्द्रपातौ च कुजबुध शशि बृहस्पति शीघ्रोच्च शनैश्चरात् मध्यान् युगाद्यावर्तपगणान् वसिष्ठ द्विज चयनान् नन्दीकृतपदात् मन्दोच्च परिधि पातात् स्पष्टीकरणाद्यार्यभटात् श्रीशेण गृहीत्वा रक्षोच्च रोमकः कृतः कन्थाः एतानेव गृहीत्वा वसिष्ठो विष्णुचन्द्रेण। एवम् अनयोर्कदाचिदपि ग्रहणादिषु भवति दीर्घणितैक्यं
यद्भवति तदु तत् गुणाक्षरवतः अस्फुटाभ्यां किमेताभ्यां। अनेन श्लोकेन संपूर्णापि विस्तृति आचार्य परंपरा प्रतिपादिता विद्यते। निम्नलिखितेषु विषयेषु ब्रह्मस्फुट सिद्धांतस्य वैशिष्ट्यम् एवम् अस्माभिर्वक्तुं शक्यते। भूभ्रमण खंडनम् इत्युक्ते आर्यभट्टस्य युगव्यवस्था निरूपणम्, ग्रहण साधने ज्ञातः जाच आनयन, एवमेव ग्रासानयनम्, दतिज्ञानम्, दृक्कर्म, पातज्ञानञ्च। अथ ब्रह्मगुप्तोक्त भूपरिधि खण्डनमपि वटेश्वरेण विहितं विद्यते। अनन्तरागतः वटेश्वरः यतो हि तदानयनं सिद्धान्तरीत्या समीचीनं नास्ति। यथा आचार्यस्य आर्यभटस्य मतखण्डनम् इत्थं कृतम् आचार्येण, यथा मध्ये मध्ये ब्रह्मस्फुटसिद्धान्ते आचार्यस्य आर्यभटस्य खण्डनं विधीयते ब्रह्मगुप्तेन। स्वयमेव नाम यत्कृतम् आर्यभटेन स्फुटं स्वगणितस्य सिद्धं तदस्फुटत्वं ग्रहणादीनां विसंवादात्। जालात्येकमपि यतो न आर्यभटः गणितकालगोलानां, न मया प्रोक्तानि ततः पृथक् पृथक् दूषणान् येषाम्। जालात्येकमपि यतो नार्यभटः इति वदति। आर्यभटः एकमपि विषयं सम्यक् न जानाति इति अत्यन्तं तीक्ष्णतया निन्दनं करोति। आर्यभटदूषणानां संख्या वक्तुं न शक्यते यस्मात्। तस्मादयम् उद्देश्यो बुद्धिमता अन्यानि योज्यानि। सः वदति आचार्येण आर्यभटेन कति तत्र दोषाः कृता इति वक्तुमेव न शक्यते इति तथा कठिनतया तस्य निन्दनं करोति। यद्यप्याचार्येण ब्रह्मगुप्तेन आर्यभटीय तत्र खण्डनं कृतं दुराग्रहात् कदाचित् कुत्रचित् वाग्बलेन वा कृतं, किन्तु स्वयं वेदकर्ता ब्रह्मगुप्तः प्राचीन आर्येभ्यः अनेकान् विशिष्टान् ग्रहसाधनादीन् गणितसम्बद्धविषयान् तत्र परीक्ष वेदविधिञ्च स्वग्रन्थे प्रतिपादितवान् इति स्पष्टं ज्ञायते। साक्षात् भास्करावतारः भास्कराचार्योऽपि एतस्य ब्रह्मगुप्तस्य महत्त्वं स्वीचकार। कृती जयति जिष्टुजो गणितचक्रचूडामणिः इति सिद्धान्तशिरोमणौ भास्कराचार्यः स्पष्टम् उल्लिखति। ब्रह्मगुप्तगुप्तम् अभिवद्य तत्र परमपि बहुस्थलेषु ब्रह्मगुप्तस्य उल्लेखं कुर्वतापि यथा अत्र ग्रन्थे ब्रह्मगुप्त स्वीकृत आगमोऽपि अङ्गीकृतः इत्युक्त्वा तद्ग्रन्थानुसारि ग्रन्थो रचितः इति प्रतीयते। वस्तुतः वस्तुविचारयुक्तं सर्वप्रथमं सर्वतो विशिष्टं विवेचनाबहुलं सिद्धान्तग्रन्थं ब्रह्मगुप्तः एव रचितवान्। भास्कराचार्यः बहुत्र स्वग्रन्थे ब्रह्मगुप्तं प्रमाणत्वेन स्वीकरोति। कदाचित् यदा सन्देहः आयाति तदा ब्रह्मगुप्तसदृशः आचार्यः अग्रे कदाचित् जन्म प्राप्य अनन्तरम् एतस्य समाधानं यच्छेत् इति तत्र मध्ये मध्ये भास्कराचार्यः वक्ति। सिद्धान्तशेखरे यद्यपि कुत्रचित् कश्चिद् विषयो लल्लोक्ततन्त्रादपि गृहीतः श्रीपतिना तथापि स्वीय तत्र ग्रन्थे स्वीयः प्रकारः अल्पीयान् एव तत्र वस्तुतस्तु स्वीकृतः भवति। अधिकांशतः ब्रह्मगुप्तप्रकाशः एव छन्दोन्तरेण तत्र लिखितः विद्यते। ब्रह्मगुप्तेन अयनांशस्य च न कृता, अनेन अयनचलनं नोपलब्धम् इति ब्रह्मस्फुटसिद्धान्ततः ज्ञायते। प्रायशः तस्य काले तत्र अयनचलनम् अत्यन्तम् अल्पमेव आसीदिति प्रायशः ज्ञायते। अयनचलन उपलब्धिः तत्र प्रत्युत खण्डयति तत्र खण्डिते इति तत्र दृश्यते। परमाल्पमिथुनान्ते द्विरात्रिनाड्यो अर्कगति वशादतः नायनयुगम् अयनवशात् स्थिरमयनद्वितीयमपि तस्मात्। वराहमिहिरो अयनचलनं सम्बद्धे सन्दिहति
सन्निहानः आसीत् तत्र अयन तत्र वराहमिहिरस्य अपि अयनस्य विषये तत्र सन्देहः आसीत् इति ब्रह्मगुप्तः अत्र उल्लिखति ब्रह्म तत्र ब्रह्मगुप्तेन अपूर्वं किञ्चिद्वस्तु तत्र प्रतिपादितं यद्भवति नतकर्म इति मन्दफल शीघ्रफल भुजान्तरादि संस्कारेण यो हि स्पष्टग्रह समागच्छति सः खगोलीयः स्वगोलीयः भवति स ग्रहः भूवासिनां कृते यत्र प्रत्यक्षो भवति स एव अस्माकं स्पष्टग्रहो भवितुम् अर्हति खगोलीयस्पष्टग्रहे यावता संस्कारेण अस्माकं स्पष्टग्रहो भवति तस्यैव संस्कारस्य नाम भवति नतकर्म इति ब्रह्मगुप्तातिरिक्तः कोऽपि प्राचीन आचार्यः एतस्य नतकर्मणः नामोल्लेखम् अपि न कृतवान् भास्कराचार्येण सिद्धान्तशिरोमणेः गणिताध्यायस्य स्पष्टाधिकारे नतकर्म आयनप्रकारः यद्यपि अभीतः अस्ति किन्तु तत्तु ब्रह्मगुप्तसिद्धान्तानुरोधेनैव तत्र कृतः अस्ति भूस्फुटातो ग्रहणे रवीन्द्वोः तिथिस्त्विदं जिष्टुसुतो जगाद इति भास्करोक्तेरपि ज्ञायते यत् एतस्य संस्कारस्य आविष्कर्ता तु ब्रह्मगुप्त एव अस्ति इति कमलाकरेण तु अस्य खण्डनं यद्यपि कृतमस्ति भास्कराचार्येण भोग्यखण्डस्पष्टीकरणं यदुक्तं तस्य मूलं तु ब्रह्मस्फुटसिद्धान्त एव भवति ध्यानग्रहोपदेशाध्याये वर्तते एव सः विषयः श्रीपतिनात्र विषये किमपि नोक्तं जाखण्डसाधने च ब्रह्मस्फुटसिद्धान्ते 50-100 मिता त्रिज्या गृहीता विद्यते 30 सनवरसेन्दुजिनातिथिविषया विषयागृहधर्मचापानाम् अर्धज्जाखण्डकानि अभुक्त्वैकं स भोग्यफलं गतभोग्यखण्डान्तरदलविकल विकलवधात् क्षतैः नवभिरवाप्तैः तद्युतिदलं युतोरं भोग्यादूनादिकं भोग्यम् एवं विविधेषु सैद्धान्तविषयेषु ब्रह्मगुप्तस्य तस्य कृतेश्च महत्त्वम् अत्यन्तं विशेषतया प्रतिभाति ब्रह्मस्फुटसिद्धान्ते बहुषु स्थलेषु स्थौल्यं तु अस्त्येव तथापि बहवो विषयाः अत्र निवेशितास्सन्ति तस्मात् सर्वश्रेष्ठः तत्र ब्रह्मगुप्तः ब्रह्मस्फुटसिद्धान्तः तत्र तेन निर्मितः इतने इति न काचित् विप्रतिपत्तिः इति प्रतिभाति अत्र एकोऽध्यायः छन्दश्चित्युत्तराध्यायः इति अस्ति यत्र लिखितानां श्लोकानां व्याख्या उपपत्तिश्च अद्यावधि केनापि न कृता तेषु तादृशं काठिन्यं तथा अशुद्धयश्च सन्ति यदर्थः मनसि सम्यक् न आयाति उपपत्तेश्च कथा कुत्र तथापि सिद्धान्तपरम्परायां स्तम्भरूपयं ग्रन्थः इति वक्तुं तत्र अस्माभिः निश्चप्रचं वक्तुं शक्यते अस्य पाठ्यग्रन्थस्य समासेन एवम् अस्माभिः सारांशः वक्तुं शक्यते सिद्धान्तपरम्परायां ग्रन्थस्यास्य महत्त्वपूर्णं स्थानं विद्यते तत्र चत्वारः ब्रह्मसिद्धान्तास्सन्ति तेषु ब्रह्मगुप्तकृतः ब्रह्मस्फुटसिद्धान्तः प्रामाणिकः इति एकः निश्चयः ब्रह्मस्फुटसिद्धान्ते विविधाः विषयाः ज्यासाधनं नतकर्म इत्यादयः संस्काराः सूक्ष्मतया प्रतिपादितास्सन्ति ग्रन्थे बहवः स्थूलताः सन्ति तथापि ब्रह्मसिद्धान्तस्य आधारभूतोऽयं ग्रन्थः इति वक्तुं शक्यते धन्यवादः।